चिन्ता कापि न कार्या निवेदितात्मभिः कदापिति भगवानपि पुष्टिस्थो न करिष्यति लोके किं जगतिं निवेदनं तु स्मर्तव्यं सर्वथा तादृशे जने सर्वेश्वरश्च सर्वात्मा निजेच्छातः करिष्यति सर्वेषां प्रभुसम्बन्धो न प्रत्येकमिति स्थितिः अतोऽन्यविनियोगेऽपि चिन्ता का स्वस्य सोऽपि चित् अज्ञानादथवा ज्ञानात् कृतमात्मनिवेदनं ये कृष्णसत्कृतप्राणे तेषां का परिदेवना तथा निवेदने चिन्ता त्याज्या श्रीपुरुषोत्तमे विनियोगेऽपि सा त्याज्या समर्थो हि हरिस्वतः लोके स्वास्थ्यं तथा वेदे हरिस्तु न करिष्यति पुष्टिमार्गस्थितो यस्मात् साक्षिणो भवताखिला सेवा कृतिर्गुरोराज्ञा बाधनं वा हरिच्छया अतः सेवा परं चित्तं विधाय स्थीयतां सुखं चित्तोद्वेगं विधायापि हरिर्यद्यत् करिष्यति तथैव तस्य लीलेति मत्वा चिन्तां द्रुतं त्यजेत् तस्मात् सर्वात्मना नित्यं श्रीकृष्ण शरणं मम वदद्भिरेव सततं स्थेयमित्येव मे मतिः चिन्ता कापि न कार्या निवेदितात्मभिः कदापिति भगवानपि पुष्टिस्थो न करिष्यति लोके किं जगतिं निवेदनं तु स्मर्तव्यं सर्वथा तादृशे जने सर्वेश्वरश्च सर्वात्मा निजेच्छातः करिष्यति सर्वेषां प्रभुसम्बन्धो न प्रत्येकमिति स्थितिः अतोऽन्यविनियोगेऽपि चिन्ता का स्वस्य सोऽपि चित् अज्ञानादथवा ज्ञानात् कृतमात्मनिवेदनं ये कृष्णसत्कृतप्राणे तेषां का परिदेवना तथा निवेदने चिन्ता त्याज्या श्रीपुरुषोत्तमे विनियोगेऽपि सा त्याज्या समर्थो हि हरिस्वतः लोके स्वास्थ्यं तथा वेदे हरिस्तु न करिष्यति पुष्टिमार्गस्थितो यस्मात् साक्षिणो भवताखिला सेवा कृतिर्गुरोराज्ञा बाधनं वा हरिच्छया अतः सेवा परं चित्तं विधाय स्थीयतां सुखं चित्तोद्वेगं विधायापि हरिर्यद्यत् करिष्यति तथैव तस्य लीलेति मत्वा चिन्तां द्रुतं त्यजेत् तस्मात् सर्वात्मना नित्यं श्रीकृष्ण शरणं मम वदद्भिरेव सततं स्थेयमित्येव मे मतिः चिन्ता कापि न कार्या निवेदितात्मभिः कदापिति भगवानपि पुष्टिस्थो न करिष्यति लोके किं जगतिं निवेदनं तु स्मर्तव्यं सर्वथा तादृशे जने सर्वेश्वरश्च सर्वात्मा निजेच्छातः करिष्यति सर्वेषां प्रभुसम्बन्धो न प्रत्येकमिति स्थितिः अतोऽन्यविनियोगेऽपि चिन्ता का स्वस्य सोऽपि चित् अज्ञानादथवा ज्ञानात् कृतमात्मनिवेदनं ये कृष्णसत्कृतप्राणे तेषां का परिदेवना तथा निवेदने चिन्ता त्याज्या श्रीपुरुषोत्तमे विनियोगेऽपि सा त्याज्या समर्थो हि हरिस्वतः
लोके स्वास्थ्यं तथा वेदे हरिस्तु न करिष्यति। पुष्टिमार्गस्थितो यस्मात् साक्षिणो भवताखिला। सेवाकृतिर्गुरोराज्ञा बाधनं वा हरीच्छया। अतः सेवा परं चित्तं विधाय स्थीयतां सुखं। चित्तोद्वेगं विधायापि हरिर्यद्यत् करिष्यति। तथैव तस्य लीलेति मत्वा चिन्तां द्रुतं त्यजेत्। तस्मात् सर्वात्मना नित्यं श्रीकृष्ण शरणं मम। वदद्भिरेव सततं स्थेयमित्येव मे मतिः। चिन्ता कापि न कार्या निवेदितात्मभिः कदापिति। भगवानपि पुष्टिस्थो न करिष्यति लोके किं च गतिं। निवेदनं तु स्मर्तव्यं सर्वथा तादृशे जने। सर्वेश्वरश्च सर्वात्मा निजेच्छातः करिष्यति। सर्वेषां प्रभुसम्बन्धो न प्रत्येकमिति स्थितिः। अतोऽन्यविनियोगेऽपि चिन्ता का स्वस्य सोऽपि चित्। अज्ञानादथवाज्ञानात् कृतमात्मनिवेदनं। ये कृष्णसत्कृतप्राणे तेषां का परिदेवना। तथा निवेदने चिन्ता त्याज्या श्रीपुरुषोत्तमे। विनियोगेऽपि सा त्याज्या समर्थो हि हरिस्वतः। लोके स्वास्थ्यं तथा वेदे हरिस्तु न करिष्यति। पुष्टिमार्गस्थितो यस्मात् साक्षिणो भवताखिला। सेवाकृतिर्गुरोराज्ञा बाधनं वा हरीच्छया। अतः सेवा परं चित्तं विधाय स्थीयतां सुखं। चित्तोद्वेगं विधायापि हरिर्यद्यत् करिष्यति। तथैव तस्य लीलेति मत्वा चिन्तां द्रुतं त्यजेत्। तस्मात् सर्वात्मना नित्यं श्रीकृष्ण शरणं मम। वदद्भिरेव सततं स्थेयमित्येव मे मतिः। चिन्ता कापि न कार्या निवेदितात्मभिः कदापिति। भगवानपि पुष्टिस्थो न करिष्यति लोके किं च गतिं। निवेदनं तु स्मर्तव्यं सर्वथा तादृशे जने। सर्वेश्वरश्च सर्वात्मा निजेच्छातः करिष्यति। सर्वेषां प्रभुसम्बन्धो न प्रत्येकमिति स्थितिः। अतोऽन्यविनियोगेऽपि चिन्ता का स्वस्य सोऽपि चित्। अज्ञानादथवाज्ञानात् कृतमात्मनिवेदनं। ये कृष्णसत्कृतप्राणे तेषां का परिदेवना। तथा निवेदने चिन्ता त्याज्या श्रीपुरुषोत्तमे। विनियोगेऽपि सा त्याज्या समर्थो हि हरिस्वतः। लोके स्वास्थ्यं तथा वेदे हरिस्तु न करिष्यति। पुष्टिमार्गस्थितो यस्मात् साक्षिणो भवताखिला। सेवाकृतिर्गुरोराज्ञा बाधनं वा हरीच्छया। अतः सेवा परं चित्तं विधाय स्थीयतां सुखं। चित्तोद्वेगं विधायापि हरिर्यद्यत् करिष्यति। तथैव तस्य लीलेति मत्वा चिन्तां द्रुतं त्यजेत्। तस्मात् सर्वात्मना नित्यं श्रीकृष्ण शरणं मम। वदद्भिरेव सततं स्थेयमित्येव मे मतिः। चिन्ता कापि न कार्या निवेदितात्मभिः कदापिति।
भगवानपि पुष्टिस्थो न करिष्यति लोके किं जगतिं निवेदनं तु स्मर्तव्यं सर्वथा तादृशे जने सर्वेश्वरश्च सर्वात्मा निजेच्छातः करिष्यति सर्वेषां प्रभुसम्बन्धो न प्रत्येकमिति स्थितिः अतोऽन्यविनियोगेऽपि चिन्ता का स्वस्य सोऽपि चित् अज्ञानादथवाज्ञानात् कृतमात्मनिवेदनं ये कृष्णसत्कृतप्राणे तेषां का परिदेवना तथा निवेदने चिन्ता त्याज्या श्रीपुरुषोत्तमे विनियोगेऽपि सा त्याज्या समर्थो हि हरिस्वतः लोके स्वास्थ्यं तथा वेदे हरिस्तु न करिष्यति पुष्टिमार्गस्थितो यस्मात् साक्षिणो भवताखिला सेवा कृतिर्गुरोराज्ञा बाधनं वा हरिच्छया अतः सेवा परं चित्तं विधाय स्थीयतां सुखं चित्तोद्वेगं विधायापि हरिर्यद्यत् करिष्यति तथैव तस्य लीलेति मत्वा चिन्तां द्रुतं त्यजेत् तस्मात् सर्वात्मना नित्यं श्रीकृष्ण शरणं मम वदद्भिरेव सततं स्थेयमित्येव मे मतिः चिन्ता कापि न कार्या निवेदितात्मभिः कदापिति भगवानपि पुष्टिस्थो न करिष्यति लोके किं जगतिं निवेदनं तु स्मर्तव्यं सर्वथा तादृशे जने सर्वेश्वरश्च सर्वात्मा निजेच्छातः करिष्यति सर्वेषां प्रभुसम्बन्धो न प्रत्येकमिति स्थितिः अतोऽन्यविनियोगेऽपि चिन्ता का स्वस्य सोऽपि चित् अज्ञानादथवाज्ञानात् कृतमात्मनिवेदनं ये कृष्णसत्कृतप्राणे तेषां का परिदेवना तथा निवेदने चिन्ता त्याज्या श्रीपुरुषोत्तमे विनियोगेऽपि सा त्याज्या समर्थो हि हरिस्वतः लोके स्वास्थ्यं तथा वेदे हरिस्तु न करिष्यति पुष्टिमार्गस्थितो यस्मात् साक्षिणो भवताखिला सेवा कृतिर्गुरोराज्ञा बाधनं वा हरिच्छया अतः सेवा परं चित्तं विधाय स्थीयतां सुखं चित्तोद्वेगं विधायापि हरिर्यद्यत् करिष्यति तथैव तस्य लीलेति मत्वा चिन्तां द्रुतं त्यजेत् तस्मात् सर्वात्मना नित्यं श्रीकृष्ण शरणं मम वदद्भिरेव सततं स्थेयमित्येव मे मतिः चिन्ता कापि न कार्या निवेदितात्मभिः कदापिति भगवानपि पुष्टिस्थो न करिष्यति लोके किं जगतिं निवेदनं तु स्मर्तव्यं सर्वथा तादृशे जने सर्वेश्वरश्च सर्वात्मा निजेच्छातः करिष्यति सर्वेषां प्रभुसम्बन्धो न प्रत्येकमिति स्थितिः अतोऽन्यविनियोगेऽपि चिन्ता का स्वस्य सोऽपि चित् अज्ञानादथवाज्ञानात् कृतमात्मनिवेदनं ये कृष्णसत्कृतप्राणे तेषां का परिदेवना तथा निवेदने चिन्ता त्याज्या श्रीपुरुषोत्तमे विनियोगेऽपि सा त्याज्या समर्थो हि हरिस्वतः लोके स्वास्थ्यं तथा वेदे
हरिस्तु न करिष्यति। पुष्टिमार्गस्थितो यस्मात् साक्षिणो भवताखिला। सेवा कृतिर्गुरोराज्ञा बाधनं वा हरीच्छया। अतः सेवा परं चित्तं विधाय स्थीयतां सुखं। चित्तोद्वेगं विधायापि हरिर्यद्यत् करिष्यति। तथैव तस्य लीलेति मत्वा चिन्तां द्रुतं त्यजेत्। तस्मात् सर्वात्मना नित्यं श्रीकृष्ण शरणं मम। वदद्भिरेव सततं स्थेयमित्येव मे मतिः। चिन्ता कापि न कार्या निवेदितात्मभिः कदापिति। भगवानपि पुष्टिस्थो न करिष्यति लोके किं च गतिं। निवेदनं तु स्मर्तव्यं सर्वथा तादृशैर्जने। सर्वेश्वरश्च सर्वात्मा निजेच्छातः करिष्यति। सर्वेषां प्रभुसम्बन्धो न प्रत्येकमिति स्थितिः। अतोऽन्यविनियोगेऽपि चिन्ता का स्वस्य सोऽपि चित्। अज्ञानादथवा ज्ञानात् कृतमात्मनिवेदनं। ये कृष्णसत्कृतप्राणे तेषां का परिदेवना। तथा निवेदने चिन्ता त्याज्या श्रीपुरुषोत्तमे। विनियोगेऽपि सा त्याज्या समर्थो हि हरिस्वतः। लोके स्वास्थ्यं तथा वेदे हरिस्तु न करिष्यति। पुष्टिमार्गस्थितो यस्मात् साक्षिणो भवताखिला। सेवा कृतिर्गुरोराज्ञा बाधनं वा हरीच्छया। अतः सेवा परं चित्तं विधाय स्थीयतां सुखं। चित्तोद्वेगं विधायापि हरिर्यद्यत् करिष्यति। तथैव तस्य लीलेति मत्वा चिन्तां द्रुतं त्यजेत्। तस्मात् सर्वात्मना नित्यं श्रीकृष्ण शरणं मम। वदद्भिरेव सततं स्थेयमित्येव मे मतिः। इति श्रीमद्वल्लभाचार्य विरचितं नवरत्नं सम्पूर्णम्।